हरिः ओम सर्वेभ्यो नमस्कारः। अहम् अस्मि सौरभ सेठः। संस्कृत लाभार्स इत्यस्मिन् ग्रुपे भवतां सर्वेषां हार्दं स्वागतं व्यवहरामि। पूर्वतनपाठे वयं सर्वे सरल संस्कृत सम्भाषणस्य सूचनापर्वविषये किञ्चित् ज्ञातवन्तः। अद्यतनपाठे वयं सर्वे अन्यस्मिन् विषये किञ्चित् जानीमः। अस्तु, कृपया सर्वे पश्यन्तु। किमस्ति? लट् लकारः वर्तमानकालः, अर्थात् अद्यतनपाठे वयं सर्वे लट् लकारस्य विषये किञ्चित् जानीमः। अस्तु वा? अस्तु अस्तु, कृपया सर्वे पश्यन्तु। किमस्ति? प्रथमपुरुषः एकवचनं। प्रथमपुरुषः एकवचनं। बालकः पठति। बालकः पठति। शिष्यः नमति। बालकः पठति। किमस्ति? बालकः पठति। अत्र बालकः कर्ता अस्ति, पठति इति क्रिया अस्ति। पठति बालकः। यदि प्रश्नं पृच्छति चेत् बालकः किं करोति? बालकः पठति। यदि प्रश्नं पृच्छति चेत् कः पठति? बालकः पठति। अत्र कर्ता क्रिया, कर्ता बालकः, क्रिया पठति च, अर्थात् बालकः पठति। बालकः कर्ता, बालकः इत्यर्थ कर्ता, पठति इति क्रिया। अस्तु वा? तदनन्तरं किमस्ति? शिष्यः नमति। शिष्यः नमति। शिष्यः नमति। शिष्यः किं करोति? शिष्यः नमति। कः नमति? शिष्यः नमति। जनकः पश्यति। जनकः किं करोति? जनकः पश्यति। जनकः पश्यति। जनकः किं करोति? जनकः पश्यति। कः पश्यति? जनकः पश्यति। पुत्रः गच्छति। पुत्रः गच्छति। पुत्रः गच्छति। कः गच्छति? पुत्रः गच्छति। तदनन्तरम् अश्वः धावति। कः धावति? अश्वः धावति। अश्वः किं करोति? अश्वः धावति। सः हसति। सः हसति। कः हसति? सः हसति। अम्बा पचति। कः पचति? अम्बा पचति। का पचति? अम्बा पचति। अम्बा इत्यत्र अम्बा स्त्रीलिङ्ग शब्दः अस्ति, अर्थात् अम्बा। का पचति? अम्बा पचति। बालिका लिखति। का लिखति? बालिका लिखति। अजा चरति। अजा चरति। शिशुः पीबति। कः पीबति? शिशुः पीबति। अत्र कृपया सर्वे पश्यन्तु, अन्तिमे ति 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 अस्ति। अस्ति ति ति ति, अर्थात् प्रथमपुरुषस्य एकवचनं रूपम् अस्ति। ति ति इत्यनेन प्रथमपुरुषस्य एकवचनं रूपम्। अस्तु वा? दक्षिणे कृपया सर्वे पश्यन्तु, दक्षिणे किमस्ति? प्रथमपुरुषस्य बहुवचनम् अन्ति। बालकाः पठन्ति। बालकाः पठन्ति। कृपया सर्वे ध्यानेन पश्यन्तु। बालकाः, बालकः, बालकाः, पठति, पठन्ति। बालकाः पठन्ति। पठन्ति इत्यत्र क्रिया, बालकः इत्यत्र कर्ता। यदि प्रश्नं पृच्छति चेत् के पठन्ति? बालकाः पठन्ति। अस्तु, के पठन्ति? बालकाः पठन्ति। बालकाः किं कुर्वन्ति? बालकाः पठन्ति। शिष्याः नमन्ति। के नमन्ति? शिष्याः नमन्ति। शिष्याः किं कुर्वन्ति? शिष्याः नमन्ति। जनकाः पश्यन्ति। जनकाः पश्यन्ति। के पश्यन्ति? जनकाः पश्यन्ति। जनकाः किं कुर्वन्ति? जनकाः पश्यन्ति। पुत्राः गच्छन्ति। पुत्राः गच्छन्ति। पुत्राः किं कुर्वन्ति? पुत्राः गच्छन्ति। के गच्छन्ति? पुत्राः गच्छन्ति। अश्वाः धावन्ति। अश्वः धावति। अश्वाः धावन्ति, अर्थात् अश्वाः धावन्ति। अश्वाः किं कुर्वन्ति? अश्वाः धावन्ति। सः हसति। सः हसति। ते हसन्ति। ते हसन्ति। सः तौ ते। ते इत्यत्र बहुवचनमस्ति। बहुवचनपदमस्ति ते। ते हसन्ति। अम्बाः पचन्ति। अम्बा पचति। अम्ब्या, अम्बाः पचन्ति। बालिका लिखति। बालिकाः लिखन्ति। किमस्ति? बालिकाः लिखन्ति। के
काः लिखन्ति बालिकाः लिखन्ति बालिकाः लिखन्ति औजाः चरन्ति काः चरन्ति औजाः चरन्ति शिशवः पिबन्ति के पिबन्ति शिशवः पिबन्ति शिशवः किं कुर्वन्ति शिशवः पिबन्ति कृपया सर्वे पश्यन्तु अत्र अन्तिमे अन्ति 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 इति पदमस्ति तदर्थं प्रथमपुरुषस्य बहुवचनं रूपमस्ति अत्र प्रथमपुरुषस्य एकवचनं रूपं ति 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 तत्र प्रथमपुरुषस्य बहुवचनम् अस्ति अन्ति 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 अन्तिमे अन्ति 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 इति सन्ति अत्र कानिचन रूपाणि सन्ति कस्मिन् विषये लट् लकारस्य विषये लट् लकार इत्युक्ते किं लट् लकार इत्युक्ते वर्तमानकालस्य प्रयोगः वयं सर्वे जानीमः लकार दश लकाराः सन्ति तत्र लट् लकार इत्यस्मिन् लट् लकार इत्यत्र वर्तमानकालस्य प्रयोगः दृश्यते तदर्थं लट् लकारस्य प्रथमपुरुषस्य एकवचनपदमस्ति पठति नमति पश्यति गच्छन्ति एतावत् एतादृशं तत्र बहुवचनपदमस्ति कि पठन्ति नमन्ति पश्यन्ति गच्छन्ति धावन्ति एतादृशम् अस्तु कृपया सर्वे गृहमध्ये इत्यादयः विषयाः सर्वे वयं जानीमः सर्वे कृपया गृहमध्ये इत्यस्मिन् विषये किञ्चित् किञ्चित् अभ्यासं कुर्वन्तु अस्तु वा अस्तु सर्वेषां सर्वसंजः कृते धन्यवादः।